ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮ ಸ್ತೋತ್ರವು ಇಷ್ಟಾರ್ಥವನ್ನು ಕೊಡುವುದು ಪುಣ್ಯಕರವು ಕುಷ್ಠ ಪೀಡಾ ಪರಿಹಾರಕವು ಸುಬ್ರಹ್ಮಣ್ಯನಿಗೆ ಪ್ರೀತಿಕರವು ಪಠಿಸುವವರಿಗೆ ದೇಹಪುಷ್ಟಿಯನ್ನು ಕೊಡತಕ್ಕದ್ದು ಸಮಸ್ತ ಮಂಗಳ ಫಲಗಳನ್ನಿತ್ತು ಪಾಪವನ್ನು ಪರಿಹರಿಸತಕ್ಕದ್ದು ಶ್ರೀ ಸುಬ್ರಹ್ಮಣ್ಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮ ಸ್ತೋತ್ರ श्रीसूत उवाच शृणुद्वं ऋषये यूयं नैमिषारण्यवासिनः अपृच्छन्नारदो नत्वा सुब्रह्मण्यानुकीर्तनम् अष्टोत्तरशतं नाम रोगनाशस्य कारणम् परात्परमृषिश्रेष्ठामुवाचाम् भुजविष्ठरः शृणु वृक्ष्यामिदे वर्षे स्कन्दस्याष्टोत्तरं शतम् इष्टसिद्धिकरं पुण्यं, कुष्ठोपद्रवनाशनम् षण्मुखस्य प्रियतमं तुष्टिदं पुष्टिवर्दनं, समस्तशुभदं, सर्वफलदं पापनाशनं, द्विषड्भुजं षण्मुखमम्बिकासुतं कुमारमादित्यसमानतेजसं वन्दे मयूरासनमग्निसम्भवम् ध्यायामि सेनान्यमभीष्टसिद्धये ॐ स्कन्दो गुहः षण्मुखश्च पालनेत्रसुतः प्रभुः पिङ्गळ कृत्तिकासूनुः शिक्किवाहो द्विषड्भुजः द्विषण्नेत्रशक्तिधरः पिशिता तारकासुरसंहर्ता रक्षो मत्तः प्रमत्त उन्मत्तः सुरसैन्यस्य रक्षकः देवसेनापतिः प्राज्ञः कृपालुर्भक्तवत्सलः उमासुतो महासेनः कुमारः क्रौञ्चदारणः सेनानीरग्निजन्मा च विशाखः शङ्कराग्मजः शिवस्वामी गणस्वामी सर्वस्वामी सनातनः अञ्चित्यक्षक्तिरक्षोभ्यः पार्वतीप्रियनन्दनः गङ्गासुतः शिवोद्भूतः अहूतः पावकात्मजः जृम्बः प्रजृम्भवजृम्बः कमलासनसंस्तुतः एकवर्णो द्विवर्णश्च त्रिवर्णश्च मनोहरः चतुर्वर्णः पञ्चवर्णः प्रजापतिरहर्पतिः अग्निगर्भः शमीगर्भो विश्वरेतासुरारिः हरिद्वर्णः शुभकरः पटुश्च पटुवेषभृत पूषा गभस्तिसत्त्वस्तश्चन्द्रवर्णकलादरः मायाधारी महामायी कैवल्यः शङ्करात्मजः विश्वयोनिरमेयात्मा तेजोनिधिरनामयः परमेष्टि परब्रह्म वेदगर्भो विराट्सुतः पुलिन्दकन्या भर्ता चा महासारस्वतः प्रभुः आश्रितानामिष्टदाता चोरघ्नो रोगनाशनः अनन्तशक्तिरानन्दः शिखण्डीकृतकेतनः डम्बः परमढम्बश्च महाढम्बो वृषाकपिः कारणोत्पत्तिदेहश्च कारणातीतविग्रहः अतिरूपो विरूपाश्च प्राणायामपरायणः विरुद्धहन्ता विरघ्नो रक्तवर्णः सुलोचनः बहुवर्णो गोपतिश्च वसुदेववरप्रदः सर्वेश्वरो लोकगुरुनश्वरासुरमर्दनः सुब्रह्मण्यो महाप्रीतो ब्राह्मणो ब्राह्मणप्रियः एवमष्टोत्तरशतनामभिः पूजितो गुहः सर्वाभीष्टप्रदाता च सुप्रसन्नो भविष्यति एवमष्टोत्तरशतं जपच्चोरादिशुङ्कले राजद्वारे विवादे च प्रतिवादिनी वादिनी, वादिनी भूत बेताल सर्पादि पीडने, त्रिवारं जापयोद्विप्रैर्गृहभक्तिसमन्वितः भस्माभिमन्त्रणं कुर्यात्तद्भस्म परिधारयेत् भस्मधारणमात्रेण सर्वपापं विनश्यति जपन्तं पुरुषं दृष्ट्वा सर्वे सर्पाद्युक् द्रवाः शीतोष्णज्वरपीडाश्च नश्यन्ति जपमात्रतःगश्च मुच्यते नात्र संशयः आयुर्वृद्धिकरं पुण्यमपमृत्युविनाशनम् इष्टार्थान् लभते नित्यं जपकारी पुमान्सदा एवं नामाष्ट शतकम् जपेद्भक्तिसमन्वितः त्रिरावृत्या पठेद्यस्तु स्कन्धभक्तिसमन्वितः एतत् स्तोत्रम् पटेभ्यस्तु स्कन्धभक्तिसमन्वितः सुप्रीतस्तस्य सान्निध्यम् ददाति शिकिवाहनः इदम् रहस्यम् परमम् मया प्रोक्तम् तवानघा साधनम् सम्पादम् पुंसो मुक्तिदम् मुनिपुङ्गवा इति श्रीसुब्रह्मण्याष्टोत्तरशतनामस्तोत्रम्